प्रीत्या दैत्यस्तव तनुमः प्रेक्षणात् सर्वतापि त्वामाराध्यन् अजितरजयन् अञ्जलिं सञ्जगाद मत्तः किं ते समभिलषितं विप्रसूनो वद त्वं व्यक्तं भक्तं भवनमवनीं वापि सर्वं प्रदास्ये तामक्षीणां बलिगृहमुपाकर्ण्य कारुण्यपूर्णोऽपि अस्योत्सेकं शमयितुमणा दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासित त्वं सर्वं देहीति तु निगतिते कस्य हास्यं न वा स्यात् विश्वेशं मां त्रिपदमिह किं याचसे बालिशस्त्वं सर्वां भूमिं वृणुकिमुमुने यालप त्वां सदृप्यन् यस्मादर्भात् त्रिपदपरिपूर्त्यक्षमः क्षेपवातान् बन्धं चासावगमत तदर्होऽपि गाढोपशान्त्यै पादत्रय्या यदि न मुदितो विष्टपैर्नापि तुष्येत् इत्युक्तेऽस्मिन् वरद भवते दातु कामे ततोऽयम् दैत्याचार्यस्तव खलु परेक्षार्थिनः प्रेरणार्थं मामादेयं हरिरयमिति व्यक्तमेवावभाषे याचत्येवं यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्याम्येव स्थिरमिति वदन् काव्यशप्तोऽपि दैत्यः विन्ध्यावल्या निजदयितया दत्तपात्याय तुभ्यं चित्रं चित्रं सकलमपि स प्रार्थयतोयपूर्वम् निस्सन्देहं दिदिकुलपदौ त्वय्यशेषार्पणं तत् व्यातन्वाने मुमुचुरुषयसामराः पुष्पवर्षम् दिव्यं रूपं तव च ददितं पश्यतां विश्वभाजाम् उच्चैरुच्चैरावृतदवतीकृत्य विश्वाण्डपाण्डम् त्वत्पादाग्रं निजपदकतं पुण्डरीकोद्भवोऽसौ कुण्ठितो यैरसि च तपुनात् यज्जलं विश्वलोकान् हर्षोत्कर्षात् सुबहुननृते केशरैरुत्सवेऽस्मिन् पेरीनिघ्नन् भुवनमचरत् जाम्बवान् भक्तिशाली तावद्दैत्यास्त्वनुमतिमृते बद्धुरारब्धयुद्धाः देवोपेदैर्भवतनुचरैस्सङ्गता वङ्गमापन् कालात्मायं वसति पुरतो यद्वशात् प्राग्जिता स्मः किं वो युद्धैरिति बलिगिरा तेतपातालमापुः पाशैर्बद्धं पदकपदिना दैत्यमुच्चैरवादीः तातीकं दिश मम पदं किं न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणय भगवन् नित्यकम्पं वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवे त्वाम् दर्भोचित्यै विगितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्तेस्तु त्रिदिवविजयी वासवत्वं च पश्चात् मत्सायुज्यं भज च पुनरेद्यन्वगृह्णा बलिं तं विप्रैसन्धानिदमगवरः पाहि वातालयेश। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। सर्वत्र गोविन्दनाम संकीर्तनं
గోవింద గోవింద. రాధే కృష్ణ.